प्रधानमंत्री नरेंद्र मोदी अद्य पूर्वोत्तरराज्येषु संक्रमणस्य स्थितौ समीक्षां करिष्यति। असम, मेघालय, मिजोरम राज्यानि समेत्य 8 राज्यानां मुख्यमन्त्रिभिः सह दृश्य-श्रव्य-परान्तर्जालीयमाध्यमेन कोरोना संक्रमणस्य वर्तमानस्थितिविषये संवादं करिष्यति। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्य-श्रव्य-माध्यमेन क्रीडकैः सह उत्साहवर्धनार्थं संवादं करिष्यति। भारतीय क्रीडकानां बृहत्तमम् आद्यदलं टोक्यो नगरं गमिष्यति। अस्मिन् खेलमन्त्रिणा अनुराग ठाकुरेण टोक्यो ओलम्पिक क्रीडार्थं भारतीयदलस्य सज्जतानां समीक्षा विहिता। कोरोना प्रतिसंघर्षे वर्तमाने सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं देशे साम्प्रतं यावत् भूयोपि 38 कोटिजनेभ्यः सूच्यौषधं संक्रमणात् स्वस्थीभूतानां मानाङ्कं 97.22% अभवत्। कोवैक्सीन् सूच्यौषधस्य आपत्कालप्रयोगाय भारत बायोटेक् संस्थया विश्वस्वास्थ्यसंघटनेन प्रदत्तः प्रलेखः यथाशीघ्रम् अनुमतेः सम्भावना। सम्पूर्णेऽपि देशे नीट इत्याख्या चिकित्सकीय प्रवेशपरीक्षा सितम्बर मासस्य 12 दिनाङ्के आयोजयिष्यते। कोविड महामार्याः प्रकोपं ध्यात्वा परीक्षाकेन्द्रेषु सुरक्षितदूरतायाः मानदण्डस्य पालनं भविष्यति। आवेदनस्य प्रक्रिया अद्य सायं 5 वादनात् नेशनल टेस्टिंग एजेंसी NTA इत्यस्य पटले प्रारब्धा भविष्यति। इराक देशस्य नासीरिया नगरे एकस्मिन् कोविड चिकित्सालये अग्निना 44 जनानां मृत्युः अभवत्। 67 जनाः तत्र व्रणिताः अपि। कोविड प्रकोष्ठस्य प्राणवायुकोशे विस्फोटकारणात् अग्निप्रसारः अभवत्। अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतीनां च स्वागतं DD न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः। देशे कोरोना विरुद्धं युद्धं प्रवर्तते। यद्यपि देशस्य अधिकक्षेत्रेषु नूतन कोरोना प्रकरणसंख्यायां नैयून्यं दृश्यते, परं महाराष्ट्र, केरलयोः पूर्वोत्तरराज्येषु च स्थितिः गभीरा अस्ति। केन्द्रप्रशासनेन एतेभ्यः राज्येभ्यः कृते कोविड सम्बन्ध दिग्निर्देशाः अपि प्रख्यापिताः। प्रधानमंत्री नरेंद्र मोदी अद्य पूर्वोत्तरक्षेत्रस्य असम, नागालैंड, त्रिपुरा, सिक्किम, मणिपुर, मेघालय, अरुणाचल प्रदेश, मिजोरम प्रभृति राज्यानां मुख्यमन्त्रिभिः सह दृश्य-श्रव्य-परान्तर्जालीयमाध्यमेन कोरोना संक्रमणस्य वर्तमानस्थितिविषये संवादं करिष्यति। टोक्यो नगरे क्रीडकानां महाकुम्भः ओलम्पिक इति विभिन्न क्रीडास्पर्धामालिका कतिपयदिवसेषु आरब्धा भविष्यति। जुलाई मासस्य 17 दिनाङ्के भारतीय क्रीडकानां प्रथमदलं टोक्यो नगरं गमिष्यति, यत्र जुलाई मासस्य 23 दिनाङ्के क्रीडास्पर्धानाम् आरम्भः भविष्यति। क्रीडकानाम् उत्साहवर्धनार्थं प्रधानमन्त्री नरेंद्र मोदी अद्य दृश्य-श्रव्य-तन्त्रमाध्यमेन क्रीडकैः सह संवादं करिष्यति। अस्मिन् कार्यक्रमे खेलमन्त्री अनुराग ठाकुरः, खेलराज्यमन्त्री निशीथ प्रमाणिकः, विधिमन्त्री किरेन रिजिजूः च उपस्थिताः भविष्यन्ति। प्रधानमन्त्रिणा क्रीडकैः सह संवादविषयकसूचना ट्विटर इति सामाजिकसञ्चारपटले प्रदत्ता। तेन लिखितं, 30 कोटि भारतीयजनानां पक्षतः अद्य अहम् ओलम्पिक क्रीडास्पर्धामालिकायां ये भारतीय क्रीडकाः भागं भजिष्यन्ति तैः सह संवादं करिष्यति। तेभ्यः शुभकामनाः च प्रदास्यति। आगच्छत वयं सर्वे मिलित्वा अस्माकं क्रीडकानाम् उत्साहवर्धनं कुर्मः। ओलम्पिक क्रीडा स्पर्धामालिकायाः कृते भारतीय क्रीडकानां सज्जतायाः सहभागितायाः च विषये खेलमन्त्री अनुराग ठाकुरः सोमवासरे दिल्ल्याम् उच्चस्तरीयसमितेः 7मोपवेशनस्य आध्यक्षं कृतवान्। उपवेशने अस्मिन् खेलराज्यमन्त्री निशीथ प्रमाणिकः उपस्थितः आसीत्। उपवेशने टोक्यो ओलम्पिक इति क्रीडास्पर्धामालिकायै ये क्रीडकाः चिताः तेषां विश्वस्तरीय प्रशिक्षणविषये चर्चा विहिता। खेलमन्त्री चीयर फॉर इंडिया इति क्रीडकोत्साहवर्धनाभियानस्य विषये अधिकारिभिः सह चर्चाम् अकरोत्। क्रीडकानाम् उत्साहवर्धनार्थं प्रधानमन्त्री नरेंद्र मोदी अद्य दृश्य-श्रव्य-तन्त्रमाध्यमेन क्रीडकैः सह यत् संवादं करिष्यति तस्य विषये खेलमन्त्री चर्चाम् अकरोत्। ध्यानास्पदं तथ्यमिदं
यत् भारतस्य 26,000 क्रीडकाः 18 क्रीडासु भागं भजितुं टोक्यो नगरं गमिष्यन्ति। देशे गत 24 होरासु संक्रमणस्य 54,137 नूतनप्रकरणानि सम्मुखीभूतानि। तत्र गतदिने एव 49,639 जना स्वास्थ्यलाभं प्राप्तवन्तः। सममेव आहत्य सक्रियप्रकरणानां संख्या 89,850,500 वर्तते। संक्रमणात् स्वस्थीभूतानां मानाङ्कं 97.22% अभवत्। अस्मात् संक्रमणात् अधुना यावत् 13,714,3 जनाः स्वस्थीभूताः। कोरोना प्रतिसंघर्षे प्रवर्तमाने सूच्यौषधप्रयोगाभियाने भारतं सतीव्रम् अग्रे वर्धमानमस्ति। केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रालयस्य अनुसारं राष्ट्रव्यापी सूच्यौषधाभियानस्य अन्तर्गतं देशे साम्प्रतं यावत् भूयोपि 38 कोटि जनाः सूच्यौषधं प्राप्तवन्तः। तत्रैव सोमवासरे 18तः 44 आयुवर्गाणां 61,16,16,00,000तोप्यधिकाः लाभार्थिनः सूच्यौषधस्य प्रथमां मात्रां स्वीकृतवन्तः। ध्येयं यत् कोरोना महामार्याः उन्मूलनाय भारते जगतः बृहत्तमं सूच्यौषधस्य प्रयोगाभियानं प्रचलति। सूच्यौषधप्रयोगाभियानस्य 78,100तमं दिनं यावत् आहत्य 37,00,000 जनेभ्यः सूच्यौषधं प्रदत्तम्। अवधेयं यत् देशे कोविड-19 इति टीकाकरणाभियानस्य तृतीयचरणान्तर्गतं 18तः 44 वयोवर्गेभ्यः लाभार्थिभ्यः साम्प्रतं यावत् 80,00,011 कोटिमिताः सूच्यौषधस्य प्रथममात्राः प्रदत्ताः। मन्त्री अमित शाह स्वः लोकसभाक्षेत्रे गान्धीनगरे 50,00,200 कोटिरूप्यकाणां विकासकार्याणाम् उद्घाटनं शिलान्यासं च कृतवान्। सेण्टर् ऑफ एक्सीलेन्स् फॉर रिसर्च एंड एनालिसिस ऑफ नार्कोटिक ड्रग्स एंड साइकोट्रोपिक्स सब्स्टांसेस् इति मादकद्रव्यशोधविश्लेषणकेन्द्रस्य उद्घाटनकार्यक्रमे गृहमन्त्रिणा उक्तं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे निर्णयोऽयं विहितः यत् मादकद्रव्याणाम् अस्माकं देशे न तु प्रवेशः न हि प्रयोगः स्यात्। संसदः प्रावेट् सत्रस्य सज्जतानां वीक्षणं ह्यः लोकसभाध्यक्षेण संसद्भवनस्य परिसरे विहितः। संसदः सत्रं जुलै मासस्य 29तमदिनाङ्कात् अगस्त मासस्य 13तमदिनाङ्कं यावत् प्रचलिष्यति। लोकसभायाः अध्यक्षः ओम बिर्लाः उक्तवान् यत् सत्रावधौ कोरोना दिङ्निर्देशानाम् अवधानं भविष्यति। प्रावेट् सत्रस्य समये संसदः उभयोः सदनयोः कार्याचरणं प्रातः 11 वादनादारभ्य सायं 6 वादनं यावत् भविष्यति। मानसून का ये सत्र जो छठा सत्र है वह 19 जुलाई से 13 अगस्त तक चलेगा। इस सत्र में कुल 19 बैठकें होगी। हमने 3 सत्र कोरोना के समय में आउट किए, जिसमें सामान्य सत्रों की अपेक्षा से ज्यादा माननीय सदस्य उपस्थित रहे। केरलराज्यस्य स्वास्थ्यविभागेन एर्नाकुलं जनपदे गर्भवतीनां महिलानां कृते जुलै मासस्य 15 दिनाङ्कात् सप्ताहद्वयं यावत् विशेषम् एकं सूच्यौषधप्रयोगाभियानम् आयोजयिष्यते। ईदृक् महिलाः समीपस्थसूच्यौषधकेन्द्रे मध्याह्नं 2 वादनतः 4 वादनं यावत् सूच्यौषधं स्वीकर्तुं शक्नुवन्ति। एतस्य अभियानस्य कृते स्वास्थ्यकर्मिणां 3 दिवसीयं प्रशिक्षणम् अपि भविष्यति। देशे प्रवर्तमाने सूच्यौषधप्रयोगाभियानस्य मध्ये सूच्यौषधनिर्मातृसमवायेन भारत बायोटेक् इत्यनेन सोमवासरे एका महत्वपूर्णा सूचना प्रदत्ता। समवायेन कथितं यत् कोवैक्सीन् इति सूच्यौषधस्य आपत्कालिकोपयोगसूच्यै
सर्वाणि व्यवहारपत्राणि जुलाई मासस्य 9 दिनाङ्कं यावत् विश्वस्वास्थ्यसङ्घटनं प्रति सम्प्रेषितानि। एतेषां व्यवहारपत्राणां समीक्षा प्रक्रिया इदानीम् आरब्धा। भारत बायोटेक इति समवायस्य अध्यक्षा डॉक्टर कृष्णा इल्ला वर्यया कथितं यत् विश्वस्वास्थ्यसङ्घटनं शीघ्रमेव कोवैक्सीन् इति सूच्यौषधस्य आपत्कालिकप्रयोगार्थम् अनुमतिं प्रदास्यति। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः उक्तवान् यत् सम्पूर्णेऽपि देशे नीट इत्याख्या चिकित्सकीय प्रवेशपरीक्षा सितंबर मासस्य 12 दिनाङ्के आयोजयिष्यते। तेन सूचितं यत् प्रवेशपरीक्षायै आवेदनस्य प्रक्रिया अद्य सायं 5 वादनात् नेशनल टेस्टिंग एजेंसी NTA इत्यस्य पटले प्रारब्धा भविष्यति। एकस्मिन् ट्वीट सन्देशे शिक्षामन्त्री कथितवान् यत् कोविड महामार्याः प्रकोपं ध्यात्वा परीक्षाकेन्द्रेषु सुरक्षित दूरतायाः मानदण्डस्य पालनं भविष्यति। एतदर्थं देशस्य 98,100 नगरेषु परीक्षायाः आयोजनं भविष्यति। ध्येयं यत् विगते वर्षे 55,100 नगरेषु इयं परीक्षा आयोजिता आसीत्। शिक्षामन्त्रिणा उक्तं यत् प्रवर्तमाने वर्षे परीक्षाकेन्द्राणां संख्यापि प्रायः 8,800-3,000 अभवत्। परीक्षाकेन्द्रेषु कोरोना दिशानिर्देशाः कठोरतया पालयिष्यन्ते। एतदनु परीक्षाकेन्द्रेषु अभ्यर्थिभ्यः मुखावरणानि वितरिष्यन्ते। विदेशमन्त्री सुब्रह्मण्यम जयशंकरः अद्य द्विदिवसीय यात्रायै तजाकिस्तानं गमिष्यति। असौ संघाई सहयोग संघटनस्य विदेशमन्त्रिणां परिषदि उपवेशनेषु च भागं भजिष्यति। विदेशमन्त्रिणाम् उपवेशने संघाई सहयोग संघटनस्य उपलब्धीनां विषये चर्चा भविष्यति। ध्यानास्पदं तथ्यमिदं यत् संघाई सहयोग संघटनस्य स्थापनायाः 20 वर्षाणि अभवन्। अस्मिन् उपवेशने विभिन्न अन्ताराष्ट्रिय विषयेषु विचाराणाम् आदानप्रदानं भविष्यति। स्वयात्रायां विदेशमन्त्री श्वः अफगानिस्तान सम्बद्ध SCO इति सम्पर्कसमूहस्य उपवेशने अपि भागं भजिष्यति। अस्मिन् उपवेशने अफगानिस्तान प्रशासनस्य सहभागिता अपि भविष्यति। इराक देशस्य नासीरिया नगरे एकस्मिन् कोविड चिकित्सालये अग्निना 44 जनानां मृत्युः अभवत्। 67 जनाः तत्र व्रणिताः। कोविड प्रकोष्ठस्य प्राणवायुकोशे विस्फोटकारणात् अग्निप्रसारः तत्र अभवत्। विम्बल्डन् विजेता नोवाक जोकोविच 30 सप्ताहेभ्यः विश्वे निजस्थानं शीर्षक्रमे स्थापितवान् अस्ति। अवधेयं यत् सोमवासरे प्रख्यापिते नूतने ATP मानाङ्के मेद्वदेव द्वितीयं स्थानं भजते। उभयोः क्रीडकयोः मध्ये 200-त्मकस्य अङ्कस्य अन्तरालः अस्ति। विम्बल्डन् स्पर्धायाः उपान्त्यचक्रे प्रविष्टः पोलेण्ड् देशस्य हुबर्ट् हुर्काज़् ATP मानाङ्कानुसारम् 11 स्थाने विराजते। कनाडायाः डेनिस् प्रथमं तावत् शीर्षस्तरीयेषु 10 क्रीडकेषु स्थानं प्राप्तवान्। सः विम्बल्डन् क्रीडायाम् उपान्त्यचक्रं यावत् प्रविष्टवान् आसीत्। एतदतिरिच्य द्वयोः अपरयोः वरिष्ठक्रीडकयोः राफेल् नडालः तृतीये स्थाने अथ रोजर् फेडरर् 9मं स्थानम् अधिगतवन्तौ। वार्तासंस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनरुपस्थास्यामः। भूयात् तावत् मङ्गलम्।